హాయ్ అండి, అందరూ ఎలా ఉన్నారు? బాగున్నారా? మా ఇంటి వరలక్ష్మీదేవి పూజ చూసేయండి నేను ఎలా చేసుకున్నానో. मास्कितः मलेत्र अस्तित्थो महा मायानीतं महदेव नाभिं पूजयामि मदनमात्रे नमः स्तमं पूजयामि अम्बुकण्ठाय नमः कण्ठं पूजयामि मुखाय नमः ओं विकृते नमः ओं विद्याय नमः ओं सर्वभूतहितप्रदाय नमः ओं श्रद्धाय नमः ओं विभूते नमः ओं सुरभये नमः ओं परमात्मिकाय नमः ओं वाचे नमः ओं पद्मालयाय नमः ओं पद्माय नमः ओं शुचे नमः ओं स्वाहाय नमः ओं सदाय नमः ओं सुधाय नमः ओं धन्याय नमः ओं हिरण्याय नमः ओं लक्ष्म्यै नमः पद्माक्षाय नमः पौत्राभिवृद्धिं मम सौख्यं देहि मे रमे मम सौख्यं देहि मे रमे कांचन भूषणः भक्ताभिमानतु रमणीमङ्गलमनरे कमलाय पुण्येतु ललितपल्लवपाणिः जलधरा वेणिः जलजलोचनराणिः साधु साधु सुग्नश्रेणिः కలియుములి వీధినే మొలక నవ్వులు జపై కూర్చుంది బంధువులు చేపించి బాగుగాను